नमो वः मीमांसा समूहे भवतां समेषां स्वागतम् अभिनन्दनं च करोमि। अद्यतनीयः विषयः वर्तते मीमांसा शब्दः। अर्थात मीमांसा शब्दे कः धातुः, कः प्रत्ययः, का परिभाषा, विविध ग्रंथेषु कुत्र अयं मीमांसा शब्दः प्रयुक्तः वर्तते इति सर्वः विचारणीयः विषयः वर्तते। अतः अत्र मया विचारः प्रस्तूयते। भवन्तः जानन्त्येव मीमांसा शब्दे मान धातुः वर्तते। अतः मान धातुना मानवदधान शाङ्भ्यो दीर्घस्य अभ्यासस्य इति पाणिनीयसूत्रेण सन प्रत्ययं विधाय दीर्घ अभ्यासादि कार्यं विधाय पुनः स्त्रीत्व विवक्षायाम् अजाद्यतष्टाप् इति पाणिनीयसूत्रेण टाप् प्रत्ययं विधाय अयं मीमांसा शब्दः निष्पन्नो भवति। मान धातुः गणद्वये पठितः वर्तते, यथा भ्वादीय गणे चुरादी गणे। भ्वादी गणे मान धातुः अर्थः वर्तते मांग पूजाया। चुरादी गणे मान धातुः अर्थः वर्तते मांग विचारः। पुनः आचार्य भट्टोजी दीक्षितेन मान धातोः अर्थः कृतः वर्तते मानिर्जिज्ञासायाम्। अतः अत्र मीमांसा शब्दस्य अर्थः भवति विचारः अथवा पूजा अथवा जिज्ञासा, अर्थत्रयं भवति। पुनः प्रश्नः भवति अस्य मीमांसा शब्दस्य का परिभाषा। तर्हि भामती टीकाकारः वाचस्पतिमिश्रः लिखति पूजित विचार वचनो ही मीमांसा शब्दः। अर्थात मीमांसा शब्दः पूजित विचारः वर्तते। अतः अयं शब्दः पूजितः विचारः जिज्ञासार्थे च वर्तते। पुनः अयं मीमांसा शब्दः कुत्र कुत्र प्रयोगः वर्तते। तर्हि तैत्तिरीय संहितायाम् अयं मीमांसा शब्दः प्रयुक्तः वर्तते, यथा उत्सृज्यां नुत्सृज्याम् इति मीमांसन्ते ब्रह्मवादिनः। इदं वाक्यं तैत्तिरीय संहितायां वर्तते। तत्रैव उक्तमस्ति मीमांसा शब्दः वैदिकः शब्दः वर्तते। पुनः उदिते होतव्यम् अनुदिते होतव्यम् इति मीमांसन्ते तस्माद् उदिते होतव्यम् तापनीय ब्राह्मण ग्रंथे इदं वाक्यं प्रयुक्तम् अस्ति। अतः विविधेषु ग्रंथेषु मीमांसा शब्दः प्रयुक्तः वर्तते। भवन्तः जानन्त्येव यूजीसी नेट परीक्षायामपि अयं प्रश्नः आयाति मीमांसा शब्दे कः प्रत्ययः, कः धातुः। अतः अत्र मया मीमांसा शब्दः विचारः कृतः। अस्तु, नमो नमः।